अथ पञ्चायतन प्रातस्मरणस्तोत्रम्। प्रातस्मरामि गणनाथमनाथबन्धुम् सिन्दूरपूरपरिशोभितगण्डयुग्मम् उद्दण्डविघ्नपरिखण्डनचण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यम्। प्रातस्मरामि भवभीतिमहार्तिनाशम् नारायणं गरुडवाहनमब्जनाभम् ग्राहाभिभूतवरवारणमुक्तिहेतुम् चक्रायुधं तरुणवारिजपत्रनेत्रम्। प्रातस्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशम् संसाररोगहरमौषधमद्वितीयम्। प्रातस्मरामि शरदिन्दुकरोज्ज्वलाभा तद्रत्नवन्मकरकुण्डलहारभूषा दिव्यायुधोर्जितसुनीलसहस्रहस्ता रक्तोत्पलाभचरणा भवतीं परेशी। प्रातस्मरामि खलु तत्सवितुर्वरेण्यं रूपं हिमण्डलमृचोधतनूर्यजूंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्माहरात्मकमलक्ष्यमचिन्त्य रूपम्। अथ नवग्रहसुप्रभातम्। ॐ ब्रह्मा मुरारिस्त्रिपुरान्धकारी भानुश्शशी भूमिसुतो बुधश्च गुरुश्च शुक्रश्च निराहुकेतवः कुर्वन्तु सर्वे मम सुप्रभातम्। अथ ऋषिसुप्रभातम्। भृगुर्वसिष्ठः क्रतुरङ्गिराश्च मनुः पुलस्त्यः पुलहश्च गौतमः रैभ्यो मरीचिश्च्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम्। सनत्कुमारः सनकः सनन्दनः सनातनोऽप्यासुरिपिङ्गलौ च सप्तर्षवाः सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभातम्। अथ पञ्चभूतसुप्रभातम्। पृथ्वी सगन्धा सरसास्थतापः स्पर्शी च वायुर्ज्वलितं च तेजः नभः सशब्दं महता सहैव कुर्वन्तु सर्वे मम सुप्रभातम्। इत्थं प्रभाते परमं पवित्रं पठेत् स्मरेद्वा शृणुयाच्च भक्त्या सुस्वप्ननाशः स्विह सुप्रभातं भवेच्च नित्यं भगवत्प्रसादात्।